अथ षडधिकशततम सर्ग सारथि सारथम हृष्ट पर सैन्य प्रदर्शन गंधर्व नगराकार समुश्रित पताकिनम युक्त परम संपन्नर्बाजि हेम मलि पताका ध्वजमालिनम् ग्रसन्तमिव चाकाशम् नादयन्तम् वसुन्धराम् प्रणाशम् परसैन्यानाम् स्वसैन्यस्य प्रहर्षणम् रावणस्य रथम् क्षिप्रम् चोदयामास सारथी तमापदन्तम् सहसा स्वनवन्तम् महाध्वजम् रथम् राक्षसराजस्य नरराजोदर्शः कृष्णबाजिसमायुक्तम् युक्तम् रौद्रेण वर्चसा दीप्यमानमिवाकाशे विमानम् सूर्यवर्चसम् तडित्पताकागहनम् दर्शितेन्द्रायुधप्रभम् धाराभिमुञ्चन्तम् धाराधरमिवाम्बुदम् स दृष्ट्वा मेघसङ्काशमापतन्तम् रथं रिपोः गिरेर्वज्राभिमृष्टस्य दीर्यतः सदृशस्वनम् विस्फारयन् वैवेगेन बालचन्द्रानतम् धनुः उवाच मातलिम् रामः सहस्राक्षस्य सारथिम् मातले पश्य सन्दब्ध मा पतन्तम् रथम् रिपोः यथापसव्यम् पतता बेगे महता पुनः समरेऽहन्तुमात्मानम् तथा नेन कृता मतिः तदप्रमादमातिष्ठ प्रत्युद्गच्छ रथं रिपो विध्वंसयितुमिच्छामि वायुर्मेघमिवोत्थितम् अविक्लवमसम्भ्रान्त मव्यग्रहृदये क्षणम् रश्मिसञ्चार नियतं प्रचोदय रथं द्रुतम् कामं न त्वं समाधेयः पुरन्दररथोचितः युतसुरामिका ग्रह स्मरये त्वम् नशिक्षये परितुष्टः सरामस्य ते नवाक्ये नमः दली प्रजोदाया मासरधम सुरसारथिरुत्तमा अपसभ्यम् ततः कुर्वन् रावणस्य महारथम् चक्रसंभूतरजसा रावणम् व्यवधूनयत् ततः क्रुद्धो दशग्रीवस्ताम्रविस्फारिते क्षणः रथप्रतिमुखम् रामम् सायकैरवधूनयत् धर्षणामर्षितो रामो धैर्यम् रोषेण लम्भयन् जग्राहसु महाबेग युधि शरासनम शरांश्च सुमहाबेगान सूर्य रश्मि समप्रभान तदुपोढ़म महद्युद्ध मन्योन्य बधकांशिनो हो ततो देवाः सगन्धर्वाः सिद्धाश्च परमर्षयः समीयुर्द्वैरथम् द्रष्टुम् रावणक्षयकाङ्क्षिणः समुत्पेतु रथोत्पाता दारुणारोमहर्षणाः रावणस्य विनाशाय राघवस्योदयाय च बवर्ष रुधि देव रावणस रथोपरी वातालिस्तीब्र व्यप्यम प्रचक्र चास्य महदृध्रकुम चास््रमणम नभस्थले येन, येन रथो याति तेन तेनाध संध्य चावृतालंका जपा पुष्पनिकाषया दृश्यते सम्प्रदीप्तेव दिवसेऽपि वसुन्धरा स निर्घाता महोल्काश्च सम्प्रपेतुर्महास्वनाः विषादयं रक्षांसि रावणस्य तदाहिताः रावणश्च यतस्तत्र प्रचाव च रक्ष गृहीता इव बाहव ताम्राह पीता सिेता पतिता सूर्यरश्म दृश्यन्ते रावणस्य सेग्रे पर्वत्य धातव गृध्रैरगता बमन्त्योज्ज्वलनम् मुखैः रणे दुर्मुखमीक्षन्त्यः संरब्धमशिवम् शिवाः प्रतिकूलम् बभौ वायु रणे पांसून्समुत्किरन् तस्य राक्षसराजस्य कुर्वन् दृष्टिविलोपनम् निपेतुरिन्द्राशनयः सैन्ये चास्य समन्ततः दुर्विसह्यस्वरा घोरा विना जलधरोदयम् दिशश्च प्रदिशः सर्वा बभूवुस्थिभिरावृताः पांशुवर्षेण महता दुर्दर्शम् च न भवतु कुर्वत्यः कलहम् घोरम् सारिकास्तद्रथम् प्रति निपेतुः शतशस्तत्र दारुणा दारुणा रुताः जघनेभ्यः स्फुलिङ्गाश्च नेत्रेभ्योऽश्रूणि सन्ततम् मुमुचुस्तस्य तुरगा स्तुल्यमग्निम् च वारि च एवम् प्रकारा बहवः समुत्पाताभयाव रावणस्य विनाशाय दारुणाः सम्प्रजगिरे रामस्यापि निमित्तानि सौम्यानि च शिवानि च बभूबुर्जयशंशीनि प्रादुर्भूतानि सर्वशः निमित्तानि ह सौम्यानि राघवः स्वजयाय वै दृष्ट्वा परमसंहृष्टो हतम् मेने च रावणम् ततो निरीक्ष्यात्मगतानि राघवो रणे निमित्तानि निमित्तकोविदः विदः च परां च निर्वृतिम् सकार युद्धे अधिकम च विक्रम इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये काव्ये युद्धकांडे षडधिक शततमः सर्गः